श्रीमद् वाल्मीकि रामायणं सुंदरकांडं त्रयस्त्रिंशः सर्गः सोऽवतीर्यद्रुमा तस्मात् द्विद्रुम प्रतिमाननः विनीतवेपः कृपणः प्रणिपत्योपहृत्य च तामब्रवीन् महातेजा हनुमान् मारुतात्मजः शिरस्यञ्जलिमादाय सीता मधुरया गिरा कानुपद्मपला साक्षी क्लिष्टकौशेय वासिनी द्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनिन्दिता किमर्थं तव नेत्राभ्यां वारिस्रवति शोकजं पुण्डरीकपलाशाभ्यां विप्रकीर्णमिवोदकं सुराणामसुराणां च नागगन्धर्वरक्षसां यक्षाणां किन्नराणां च का त्वं भवसि शोभने का त्वं भवसि रुद्राणां मरुतां वा वरानने वसूनां वा वरारोहि देवता प्रतिभासि मे किं नु चन्द्रमसाहीना पतिता विबुधालयात् रोहिणी ज्योतिषां श्रेष्ठा श्रेष्ठा सर्वगुणाधिका का त्वं भवसि कल्याणी त्वमनिन्दितलोचने कोपाद्वा यदि वा मोहात् भर्तारमसि तेक्षणे वसिष्ठं कोपयित्वा त्वं वासि कल्याण्यरुन्धति को नु पुत्रः पिता भ्राता भर्ता वा ते सुमध्यमे अस्मान् लोकादतुं लोकं गतं स्वमनुशोचसि रोदनादिति दिश्वासाद् भूमि संस्पर्शनादपि नत्वा ते देवीमहं मन्ये राज्ञसंज्ञावधारणात् व्यञ्जनानि हिते यानि लक्षणानि च लक्षये महिषी भूमिपालस्य राजकन्या च मे मता रावणेन जनस्थानात् बलात् प्रमतिता यदि सीता त्वमसि भद्रं ते तन्ममाचक्ष्व पृच्छतः यथा हि तव वै दैन्यं रूपं वाचा प्रतिमानुषं तपसा चान्वितो वेशस्त्वं राम महिषी ध्रुवं सा तस्य वचनं श्रुत्वा रामकीर्तन हर्षिता उवाच वाक्यं वै देहि हनुमन्तं द्रुमाश्रितं पृथिव्यां राजसिंहानां मुख्यस्य विदितात्मनः स्नुषा दशरथस्याहं शत्रुसैन्यप्रणाशिनः दुहिता जनकस्यादं जनकस्याहं वैदेहस्य महात्मनः सीतेति नाम्ना चोक्ताहं भार्या रामस्य धीमतः समा द्वादशात् तत्राहं राघवस्य निवेशने भुञ्जानामानुषान् भोगान् सर्वकामसमृद्धिनी ततस्त्रयोदशे वर्षे राज्ये चेक्ष्वाकुनन्दनम् अभिपेशयितुं राजा सोपाध्याय प्रचक्रमे तस्मिन् संभ्रियमाने तु राघवस्याभिषेचने कैकेयी नाम भर्तारम् इदं वचनमब्रवीत् सपिबेयं न कादेयं प्रत्यहं मम भोजनम् एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते यत्तदुक्तं त्वया वाक्यं प्रीत्या नृपति सत्तम तच्छिन्न विततं कार्यं वनं गच्छतु राघवः स राजा सत्यवाग्देव्या वरदानमनुस्मरन् मुमोह वचनं श्रुत्वा कैकेय्या क्रूरमप्रियं ततस्तं स्थविरा राजा सत्यधर्मे व्यवस्थितः ज्येष्ठं यशस्विनं पुत्रं रुदन् राज्यमयाचत सपितुर्वचनं श्रीमान् अभिषेकात् परं प्रियं मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान् तद्यान्न प्रतिगृह्णीयात् सत्यं ब्रूयान्न वानृतम् अपि जीवितहेतोर्हि रामः सत्यपराक्रमः सविहायोत्तरीयाणि महार्हाणि महायशाः विसृज्य मनसा राज्यं जनन्यै मां समादिशत्।
साहं तस्याग्रह तस्तूर्णं प्रस्थितवनचारिणी नहि मे तेन हीनाया वासस्वर्गेऽपि रोचते प्रागेव तु महाभागः सौमित्री मित्रनन्दनः पूर्वजस्यानुयात्रार्थे कुशचीरैरलङ्कृतः ते वयं भर्तुरादेशं बहुना बहुमान्यदृढव्रताः प्रविष्टा स्म पुरा दृष्टं वनं रा गम्भीरदर्शनं वसतो दण्डकारण्ये तस्याहमितौजसः राक्षसापहृता भार्या रावणेन दुरात्मना द्वौ मासौ तेन मे काले तेन मे कालो जीवितानुग्रहकृतः ऊर्ध्वं द्वाभ्यां तु मासाभ्यां ततस्त्यक्ष्यामि जीवितम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे त्रयस्त्रिंशः सर्गः।